शिवाय। ओम नमः शिवाय। अच्युतं केशवं राम नारायणं कृष्ण दामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिका वल्लभं जानकी नायकं रामचन्द्रं भजे। जानकी नायकं रामचन्द्रं भजे। नीलाम्बुजश्यामलकोमलाङ्गं सीतासमारोपितवामभागं पाणौ महासायकचारुचापं नमामि रामं रघुवंशनाथं। नमामि रामं रघुवंशनाथं। धन्यवादाः। अद्याहं संस्कृत भाषायामेव वदामि। मां दृष्ट्वा हसिष्यन्ति भवन्तः। मया शिरोमुण्डितं कारितम्। अद्य चैत्रमासस्य पूर्णिमा अस्ति। अद्य हनुमत् जयन्ती अस्ति। अस्मात् कारणात् मया शिरोमुण्डितं। नास्ति आश्चर्यं। भवतु। अद्य मम व्याख्यायाः विषयः अस्ति संस्कृते व्याख्या कथं लेखनीया। यद्यपि अद्य अस्मच्छात्राः संस्कृते व्याख्यां लिखन्ति, सर्वप्रथम त्रयः बिन्दवः लिख्यन्ते। सर्वोपरि संकेतः, तदनन्तरं सन्दर्भः, ततश्च प्रसंगः, सर्वान्ते च व्याख्या इति बिन्दुः लिख्यते। किन्तु सामान्य रूपेण अर्थः एव लिख्यते। सामान्य अर्थ लेखनमेव व्याख्या न भवति। अस्मिन् विषये महाकवि माघस्य शिशुपाल वधमिति महाकाव्यस्य प्रथम सर्गस्य प्रथमः श्लोकः मया व्याख्यार्थं चयनितः। एतत्तु सर्वे जानन्ति यत् महाकवि माघेन शिशुपालवधं लिखितं। शिशुपालवधे 20 सर्गाः वर्तन्ते। संस्कृत जगति नूनमेव अस्य महाकाव्यस्य सर्वोत्कृष्टं महत्त्वं विद्यते। कथ्यते मेघे माघे गतं वयः केनचित् पृष्टं कमपि यत् किं किं पठितं तेन भणितं मया 2 ग्रन्थौ पठितौ। एकं मेघदूतं, द्वितीयं च शिशुपालवधम्। अनयोरेव पठने मम जीवनं व्यतीतं। भवतु। अद्य मया शिशुपालवधस्य प्रथम सर्गस्य प्रथमः श्लोकः व्याख्यारूपे प्रस्तुतीक्रियते। लिखितमस्ति महाकविना प्रथमः श्लोकः तेन वस्तु सूचना जायते यत्
देव समूहा संत्रस्ता आसन। शिशुपाल द्वारा तेषां संदेशं गृहीत्वा देवर्षि नारदः आकाशमार्गात् द्वारिकापुरीम् आयाति। तत्र द्वारिकापुरीधीशः भगवान् श्रीकृष्णः आसीत्। एनं भूमिकामुपलक्ष्य महाकविना एकः श्लोकः लिखितः अस्ति। सः श्लोकः प्रथमः एव विद्यते। श्रेयः पतिः श्रीमतिशासितुं जगत् जगन्निवासो वसुदेव सद्मनि। पुनः श्रूयन्ताम्। श्रेयः पतिः श्रीमतिशासितुं जगत् जगन्निवासो वसुदेव सद्मनि। वसन्तदर्शावतरन्तमम्बराद्धिरण्यगर्भाङ्गभुवं मुनिं हरिः गर्भाङ्गभुवं मुनिं हरिः। वसन्तदर्शावतरन्तमम्बरात् हिरण्यगर्भाङ्गभुवं मुनिं हरिः। अस्य सम्पूर्णस्य श्लोकस्य सामान्यरूपेण सूक्ष्मः अन्वयो जायते। हरिः नारदं ददर्श। मया व्याख्या करिष्यते। ददर्श इति क्रिया दृश्यधातु लिट्लकारे प्रथम पुरुषे एकवचने च संपद्यते। अस्य श्लोकस्य पूर्वदेव यथा मया कथितः संदर्भो भविष्यति, प्रसंगोपि पूर्वदेव भविष्यति, किंतु व्याख्यायां परिवर्तनम् आवश्यकरूपेण भविष्यति। श्रूयन्तां। मया केवला व्याख्या क्रियते। संदर्भः प्रसंगः मया सूक्ष्म रूपेण कथितः पूर्वमेव। व्याख्या कीदृशी? विलोक्यन्ताम्। अस्मिन् श्लोके मंगलाचरणस्य परंपरा महाकविना प्रस्तुतीकृता। काव्यशास्त्रीय ग्रंथे शास्त्रीय विधानं विद्यते। आदौ नमस्क्रियाशीर्वा वस्तु निर्देश एव वा। पुनः श्रूयताम्। आदौ नमस्क्रियाशीर्वा वस्तु निर्देश एव वा। आदौ नमस्क्रिया आशीर्वचन अथवा वस्तु निर्देश कार्य। अत्र कीदृशी परंपरा निर्धारिता अस्ति महाकविना? अस्मिन् पद्यरत्ने कोऽपि देवो न विद्यते यस्य प्रणामं कृतम्। अस्मिन्नेव श्लोके कश्चिदपि आशीर्वादोऽपि न दीयते। अत्र हरिः नारदं ददर्श इति कथनेन नूनमेव कथा अग्रे चलिष्यति। कृष्ण नारदयोः सम्मेलनं भविष्यति इत्यपि सारे विषयाः समायास्यन्ति इति वस्तुरूपेण अथवा कथा वस्तुरूपेण महाकविना सूचितमस्ति। अस्मिन् पद्यरत्ने श्री शब्द द्वारा श्लोकस्य प्रारंभः कृतः। अत्रापि शास्त्रीय विधानं विद्यते। कथ्यते देवतावाचकाः शब्दाः ये भद्रादिवाचकाः ते सर्वे नैव निन्द्याः श्रीलिपितो गणितोऽपि वा। यस्मिन् कस्मिन्नपि श्लोके यदि
देवतावाचकाः शब्दाः समायान्ति अथवा एवं प्रक्रिया जायते नूनमेव तत्पद्यं पुण्याधायकं भवति। अग्रे भी मया कथ्यते किं कथ्यते विलोक्यन्तां श्रूयन्तां च अस्मिन् पद्यरत्ने श्रियः पतिः श्रीमतिशासितुं जगत् जगन्निवासो वसुदेव सद्मनि जगत् जगदिति पदम समायातम अस्तु। आचार्य मम्मट द्वारा यथानुप्रासस्य व्याख्या परिभाषा कृतास्ति तदनुसारम् अद्य छेकानुप्रासो भविष्यति। पुनः श्रूयताम् जगत् जगत् श्रियः पति श्रीमतिशासितुं जगत् जगन्निवासो जगत् जगत् शोभनम् श्रूयते। तदनन्तरम् अहं वच्मि यदि कस्मिंश्चित् श्लोके हरेर्नाम युधिष्ठिरस्य नाम भगवत्याः सीतायाः नाम समायाति तत् पद्यं नूनमेव पद्यरत्नं भवति। तथा च तत्पद्यं निश्चित रूपेण पुण्यं ददाति। कथितमस्ति श्लोकः पुण्यश्लोको नलो राजा पुण्यश्लोको युधिष्ठिरः पुण्यश्लोका च वैदेही पुण्यश्लोको जनार्दनः। अस्मिन् श्लोके हरिः स्मर्यते। हरिः कोऽस्ति? अस्मिन् विषये अमरकोशे लिखितमस्ति हरि शब्दः अनेकार्थवाची विद्यते। यथा मया पठ्यते यमानिलेन्द्र चंद्रार्क विष्णु सिंहांशु वाजिषु शुकाहि कपिभेकेषु हरिर्ना कपिलेषु त्रिषु। अस्तु हरि शब्दस्य यद्यपि अत्र अनेके अर्थाः सम्भवन्ति किन्तु प्रसंगानुसारम् अत्र हरि शब्दः विष्णुं सूचयति। किन्तु नारद महोदयः द्वारिकापुरीं प्राप्तः तत्र द्वारकाधीश रूपेण विष्णुर्न विद्यते श्री कृष्णो विद्यते। अस्तु यदि हरि शब्दस्य विष्णुरिति अर्थः करिष्यते समीचीनं व्याख्यानं भविष्यति। अस्तु एकत्र अन्यत्रापि कथितमस्ति राघवत्वे भवे सीता रुक्मिणी कृष्ण जन्मनि। यदि भगवान राम रघुकुले अयोध्या नगरे जायते तदा तस्य पत्नी अस्माकं माता सीता भवति। किन्तु स एव ब्रह्म यदि द्वारिकापुरीं निवसति तत्र तस्य श्रीकृष्णस्य पत्नी रुक्मिणी भवति। अस्तु हरिः नारदं ददर्श इति पदस्य इति वाक्यस्य इति अन्वयस्य अर्थो जायते श्रीकृष्णः नारदं ददर्श। विलोक्यन्ताम् अस्मिन् पद्यरत्ने सृष्टि प्रक्रिया वर्णिता अस्ति। हिरण्यगर्भाङ्गभुवं मुनिं हरि। हिरण्यगर्भाङ्गः कः कथ्यते? हिरण्यगर्भाङ्गभू कः कथ्यते? तस्मिन्नेव क्रमे अहं वच्मि। अमरकोशे कथितमस्ति हिरण्यगर्भो लोकेशः स्वयंभू चतुराननः
ब्रह्मणा पर्याया हिरण्यभू। हिरण्य इति शब्दस्य अर्थः स्वर्णरूपेण भवति। अत्र हिरण्य गर्भांगभू कः अस्ति, एषा व्याख्या कार्या। श्रूयन्ताम्। लिखितमस्ति अस्माकं ग्रन्थे यत् सृष्टि प्रक्रियायाम् आप एव ससर्जादौ जलम पृथिव्या जलम अस्मिन् जगति प्रथमा सृष्टि। कालिदासेनापि कथितमस्ति या सृष्टिः सृष्टुराद्या तस्मिन्नेव क्रमे अहं वच्मि। अस्मिन् श्लोके सृष्टि प्रक्रिया प्रथिता महाकविना। कथं? श्रूयन्ताम्। लिखितमस्ति अन्यत्र आप एव ससर्जादौ निखिले जगति जलमेवासीत् तस्मिन् जले बीजम् अवासृजत्। अप एव ससर्जादौ तासु बीजमवासृजत् तद् बीजम् अभवत् हैमम्। एवं हेम्नः एव ब्रह्मणः जन्म जातम्। अस्मादेव कारणात् अस्मिन् पद्ये रत्ने महाकविना सृष्टि प्रक्रियायां ब्रह्मणः कृते हिरण्यगर्भांगभू इति शब्दस्य प्रयोगः कृतः। एवमेव अहं वच्मि। अस्मिन् पद्यरत्ने संभवतः भवन्तो जानन्ति पद्यं किं भवति। एषा प्रश्नो जायते सर्वेषां मनसि। एषा प्रश्नो जायते पद्यं किं भवति, पद्यं किं कथ्यते, पद्यं कस्मात् कथ्यते। श्रूयन्ताम्। लिखितमस्ति पद्यं चतुष्पदी। चतुष्पदी पद्यं भवति। अस्मात् कारणात् पद्यरत्नमेतत् श्रियापतिः श्रीमतिशासितुं जगत् जगन्निवासो वसुदेव सद्मनि वसन्तदर्शावतरन्तमम्बरात् हिरण्यगर्भांगभुवं मुनिं हरि इति पद्यरत्ने महाकवि माघेन वंशस्थ नामकं छन्दः लिखितमस्ति। वंशस्थ छन्दस्य लक्षणं निर्विवाद रूपेण स्पष्टमस्ति। जतौ तु वंशस्थमुदीरितं जरौ। अत्र चत्वारः गणाः जायन्ते। जतौ तु वंशस्थमुदीरितं जरौ। अस्मात् कारणात् अत्र वंशस्थं नाम छन्दः। अस्य पद्यरत्नस्य पदे पदे माहात्म्यं जायते। एवं विद्वद्भिः व्याख्या कृता संस्कृते। तेषां मतमनुसृत्य मयापि समयानुसारं यथावश्यकं भवति तथैव मयापि अत्र व्याख्या कृता। मया अनुभूयते यत् मया संपादिता एषा व्याख्या छात्राणां कृते, संस्कृत सुधी जनानां कृते लोकोपकारिणी नूनमेव भविष्यति। सर्वे सर्वाश्च संतुष्टा भविष्यन्ति। अस्तु संक्षेपेण अंतिम रूपेण च अहं सर्वान् प्रति शुभकामनां प्रस्तुतीकरोमि। सर्वस्तरतु दुर्गाणि सर्वो भद्राणि पश्यतु सर्वः कामानवाप्नोतु सर्वस्तत्र नन्दतु सर्वः सर्वत्र नन्दतु इति शम्। ओम।
ओम